त्वासाम्बं शिवं ब्रह्मनागेशः कुरुते सुधीः बालानां सुखबोधाय परिभाषयन्तु शेखरम्। इदानीं परिभाषयन्तु शेखरे द्वात्रिंशत्तमा परिभाषा पठनीया। तत्र एकं सूत्रम् इतः पूर्वं पठनीयं। सूत्रान्तात् ठक् इति एकं सूत्रम्। चतुर्थाध्यायस्य द्वितीयपादे तत्र वस्तुतः क्रतूक्तादिसूत्रान्तात् ठक् इति सूत्रस्वरूपं। किं क्रतूक्तादिसूत्रान्तात् ठक्? क्रतुविशेषवाचिभ्यः उक्तादिभ्यश्च सूत्रान्ताच्च ठक् प्रत्ययः भवति। तदधीते तद्वेद। तद्धितप्रत्ययः विधीयते। अर्थः कः इत्युक्ते तत् अधीते तत् वेद। किमपि कस्यापि अध्ययनं करोति अथवा किमपि सः किं पूर्वमेव ज्ञातवान्, किमपि वेद, तदधीते तद्वेद इत्यर्थः। द्वितीयं सूत्रमस्ति क्रतु उक्तादि सूत्रान्तात् ठक्। क्रतुः नाम यागः। एवञ्च यागविशेषवाचिभ्यः प्रातिपदिकेभ्यः ठक् प्रत्ययः भवति। कदा? तत् वेद, तादृशयागम् अधीते अथवा यागं वेद इत्यर्थे ठक् प्रत्ययः। यागम् इत्युक्ते तत्सम्बद्धविषयाः अर्थाः। कर्तुविशेषवाचिभ्यः तद्वत् उक्तादिः इति कश्चन गणः। कः? उक्तादिः। सूत्रान्तम् एकं प्रातिपदिकं येभ्यः ठक्। अणः अपवादः। अग्निष्टोमम् अधीते वेद वा अग्निष्टोमिकः। अग्निष्टोमयागः विद्यते। तादृशयागसम्बद्धवेदभागान् सः अधीते। तदानीम् अग्निष्टोमम् अधीते इति विग्रहः। अग्निष्टोम अण् प्रत्ययः। आदिवृद्धि आग्निष्टोम अण् नकारस्य लोपः अग्निष्टोम अ बसंज्ञा भवति। यस्य इति चेत् मकारोत्तरकारस्य आग्निष्टोम अ आग्निष्टोमः। एवञ्च यः अग्निष्टोमम् अधीते सः आग्निष्टोम। अग्निष्टोमं वेद जानाति सः। सोपि अण् इति उक्तवान् वा? अण् प्रत्ययः नास्ति, ठक् प्रत्ययः अनवधानेन उक्तवान्। ठक् प्रत्ययः। एवञ्च ठक् कित् इति कृत्वा आदिवृद्धिः आग्निष्टोम ठक्। ठस् एकः इति तत्र ठकार ठ इत्यस्य इक आदेशः। इक् अ इक ठक् इत्यत्र अकारः अवशिष्टः किल, योजनेन अ। एवञ्च इक आग्निष्टोम इक मकारोत्तरकारस्य यस्य च लोपः आग्निष्टोम इक आग्निष्टोमिकः। यः अग्निष्टोमम् अधीते सः वेद अग्निष्टोमिकः। वाजपेयिकः। वाजपेयः इति यागनाम। क्रतुविशेषवाचि प्रातिपदिकम्। एवञ्च वाजपेयम् अधीते इति वाजपेयिकः। वाजपेयं वेद इति वाजपेयिकः। उक्तादिभ्यः औक्थिकः। किम्? औक्थिकः। लौकायतिकः। लोकायतम् अधीते इति लौकायतिकः। लोकायतं वेद इति लौकायतिकः। नास्तिकशास्त्रं वेद इत्यर्थः। सूत्रान्तात् वार्तिकसूत्रम् अधीते इति वार्तिकसूत्रिकः। वार्तिकसूत्रम् इति एकं प्रातिपदिकं। तत् कथमस्ति? सूत्रान्तं विद्यते। सूत्रान्तं प्रातिपदिकं। सूत्रशब्दः अन्ते यस्य तत् सूत्रान्तं प्रातिपदिकम् अस्ति वा? वार्तिकसूत्रं पठति कश्चन। प्रधानसूत्रं यथा अस्ति तद्वत् वार्तिकसूत्रम् इति एकं। वार्तिकम् इति स्वीकुरु। तत् अधीते वार्तिकसूत्राणि अधीते। वार्तिकसूत्र ठक् आदिवृद्धिः। वा इत्यत्र आकारस्य पुनः आकारः। वार्तिकसूत्र ठक् इक वार्तिकसूत्र अन्य सर्वं भवति वार्तिकसूत्रिकाः। संग्रहसूत्रम् इति एकं सूत्रं। संग्रहसूत्राणि अधीते इति सांग्रहसूत्रिकाः। एवं भवति। एवम् एकं सूत्रम्। आधिकारसूत्रिकः।
अधिकारसूत्राणि अधीते इति आधिकारसूत्रिकः इत्येवं भवति। तदनन्तरं दशान्तात् डः किं दशान्तात् डः तत् पाठितं किल युष्मभ्यं तत् पाठितं किल पञ्चमाध्यायस्य तदा द्वितीयपादे 45तमं सूत्रम् एवं वा 45 तदस्मिन्नधिकमिति दशान्तात् डः तदस्मिन्नधिकमिति दशान्तात् डः इदानीं एकादश एकम् इदानीं सहस्रमस्ति सहस्रम् इत्युक्ते 1000 रूप्यकाणि सन्ति सहस्रं तत्र मया तावत् 11 रूप्यकाणि अधिकतया तत्र निक्षिप्तानि पाठितं किल एतत् सर्वं गतवर्षे पाठितं विस्मृतं भवति किल सर्वं भवतु एवं 11 अधिकम् अस्ति अस्मिन् सहस्रे इति वक्तव्यम् 11 तत् कथमस्ति प्रातिपदिकम् अस्ति पुनः कथमस्ति दशान्तमस्ति तदस्मिन् अधिकम् एवञ्च 11 अधिकतया सन्ति अस्मिन् कुत्र इत्युक्ते सहस्रे इत्यर्थे डा प्रत्ययः 11 ड तदानीं किं भवति 11 अण् इत्यस्य लोपः भवति यतः डा इति डित् भवति अतः अण् इत्यस्य लोपः 11 सहस्रम् इत्युक्ते 1011 तस्य 11 इति नाम इत्युक्ते 11,000 विद्यते किल तस्य 11,000 इति नाम न 11,000 11 तदस्मिन्नधिकमिति दशान्तात् डः अत्र दशान्तात् प्रातिपदिकात् डप्रत्ययः भवति तदुक्तं तदनन्तरम् अन्यत् सूत्रं किमस्ति एकगोपूर्वात् किम् तत् कुत्र अस्ति पञ्चमाध्यायस्य द्वितीयपादस्य 18अधिकशततमं सूत्रम् एकगोपूर्वात् किं पुनः वद एकगो गोपूर्वात् ठञ् नित्यम् एकगोपूर्वात् इत्युक्ते एकपूर्वात् गोपूर्वाच्च प्रातिपदिकात् नित्यं कः प्रत्ययः ठञ् प्रत्ययः भवति मत्वर्थे मत्वर्थः नाम तदस्मिन् अस्ति तदस्य अस्ति इति 100 अस्य अस्ति इति ऐकशतिकः 100 इति शब्दः इति प्रातिपदिकं कथमस्ति किम् एकपूर्वमस्ति 100 इत्यत्र एक इति शब्दः पूर्वः अस्ति अतः 100 शब्दः एकपूर्वः एकपूर्वात् प्रातिपदिकात् मत्वर्थे कः ठञ् प्रत्ययः भवति 100 अस्य अस्ति इति 100 अस्य अस्ति इति ऐकशतिकः अयं तावत् यस्य निकटे 100 रूप्यकाणि सन्ति अथवा एकाधिक 100 रूप्यकाणि सन्ति सः ऐकशतिकः निष्पत्तिः कथम् 100 ठञ् तावत् ञत् तद्धितप्रत्ययः आदिवृद्धिः ऐकशत ठञ् इत्यत्र ञकारस्य हलन्तं लोपः ठ आ ठकारस्य ठस्य एकः इक् आ ऐकशत इक तकारोत्तर अकारस्य भसंज्ञा सर्वस्य यस्य इति चेत् लोपः ऐकशत् आ ऐकशत ऐकशतिकः रामानुजः ऐकशतिकः अतः तेन साकं चायपानार्थं वयं गच्छामः सः ऐकशतिकः इदानीं 100 रूप्यकाणि तस्य निकटे सन्ति एवञ्च न केवलं चाट् अपि कर्तुं पारयामः बालाजीम् अथवा अन्यत् विद्यते किल नाम किं मञ्च् तत्रापि गत्वा चाट् कर्तुम् ऐकशतिकः सः इति तदानीं तत्र एकपूर्वात् एकगोपूर्वात् ठञ् नित्यम् एकपूर्वात् प्रातिपदिकात् गोपूर्वात् कथं गोशतम् अस्य अस्ति इति अस्य निकटे 100 गावः सन्ति एवञ्च गोशतम् अस्ति तदानीं गोशतं प्रातिपदिकं कथमस्ति गोपूर्वं विद्यते
तस्मात् ठञ् प्रत्ययः गोशत ठञ् तदनन्तरं आदिवृद्धिः गौशत ठञ् इक आदेशः गौशतिकाः तस्य निकटे तावत् 100 गावः सन्ति अतः तस्य गृहं यदि गच्छामः तर्हि प्रतिक्षणं तक्रम् उपलभ्येत दधि नवनीतं घृतम् एतत् सर्वं वयं तावत् भोक्तुं शक्नुमः इति वदति कस्य अयम् एवमस्ति वा गौशतिकः भवतु एवञ्च अयं विषयः एकपूर्वात् गोपूर्वाच्च प्रातिपदिकात् ठन् प्रत्ययः भवति त्रीणि सूत्राणि पाठितानि वा इदानीं पृच्छति सम्यक् पश्य सूत्रान्तात् क्रतूक्तादिसूत्रान्तात् ठक् इत्यत्र कुत्र अस्ति तत् चतुर्थाध्याये अस्ति दशान्तात् डः इति तत्तावत् तदस्मिन् अधिकमिति दशान्तात् डः तदपि पञ्चमाध्यायस्य द्वितीयपादे एकगोपूर्वात् ठञ् नित्यं तदपि कुत्र अस्ति पञ्चमाध्याये सर्वत्र प्रातिपदिकात् इति अनुवर्तते किल तर्हि प्रातिपदिकात् इति विशेष्यं स्वीकृत्य सूत्रशब्दं विशेषणं स्वीकृत्य यदि येनविधिस्तदन्तस्य इत्यस्य सञ्चारं कुर्मः स्वतः एव सूत्रान्तात् प्रातिपदिकात् इति भवति किल तद्वत् दशान्तात् दश इत्युक्ते एव दशान्तात् प्रातिपदिकात् इति उपलभ्यते एकपूर्वात् गोपूर्वात् इति वदामः तत् किमर्थम् एकगोपूर्वात् इति वदति किल तत्र कः इत्युक्ते पूर्वशब्दः मास्तु एक इति प्रातिपदिकात् ठञ् गो इति प्रातिपदिकात् ठञ् इति वदामः तन्न तथा न भवति सत्यं तथा न अत्र अन्यथा प्रश्नः इदानीं किम् एकपूर्वात् प्रातिपदिकात् ठञ् इति अर्थः अस्माकम् इष्टः तेन किं रूपं सिद्ध्यति ऐकशतिकः इति रूपं सिद्ध्यति गोपूर्वात् प्रातिपदिकात् ठञ् इत्यर्थः अस्माकम् इष्टः तेन किं भवति गोशतिकः इति रूपं भवति गौशतिकः इति रूपं भवति इदानीं पूर्वशब्दः मास्तु भोः तत्र एकप्रातिपदिकात् गोप्रातिपदिकात् इत्येव वदामः तेन किं भवति 100 विद्यते किल तस्यापि एकप्रातिपदिकत्वम् आनयामः तत्र गोशत इत्यत्र गोप्रातिपदिकत्वम् आनयामः केन व्यपदेशिवद्भावेन आनयामः व्यपदेशिवद् यतः मया किमुक्तं येन विधिस्तदन्तस्य इति उक्तं किल व्यपदेशिवद्भावेन तत्सर्वम् आनेतुं शक्नुमः किल इति सः पृच्छति केवलसूत्रशब्द दशनशब्द एकशब्दादिष्वपि प्रवृत्तिः व्यपदेशिवद्भावात् स्यात् अत आह मया अन्यथा उक्तं येन विधिस्तदन्तस्य उक्तं तन्मास्तु इदानीम् अस्य किं लक्षणम् उक्तं सूत्रान्तात् तस्य किम् उक्तम् उदाहरणं किं कुर्मः संग्रहसूत्रम् अधीते संग्रहसूत्रम् अधीते संग्रहसूत्रशब्दः कथमस्ति वस्तुतः सूत्रान्तं प्रातिपदिकम् अतः तत्र कः प्रत्ययः ठक् प्रत्ययः तेन सांग्रहसूत्रिकः इति सिद्ध्यति किल सूत्रम् अधीते इति अस्ति तत्रापि ठक् प्रत्ययः भवति वा केन भवति व्यपदेशिवद्भावेन भवति संग्रहसूत्रशब्दः वस्तुतः सूत्रान्तं प्रातिपदिकं सूत्रशब्दः तावत् सूत्रान्तं प्रातिपदिकं नास्ति तथापि व्यपदेशिवद्भावेन सूत्र इति प्रातिपदिकमपि सूत्रान्तमिति स्वीकृत्य ततः परत्रापि किं कर्तुं शक्नुमः ठक् प्रत्ययं कर्तुं शक्नुमः दशान्त एकादश इति प्रातिपदिकं वस्तुतः दशान्तं विद्यते केवल दशप्रातिपदिकं दशन् इति नकारान्त प्रातिपदिकं विद्यते किल तत्रापि व्यपदेशिवद्भावेन दशान्तत्वम् आनेतुं शक्नुमः तद्वत् केवल एकशब्दः विद्यते एकगोपूर्वादि इत्यत्र 100 एव एकपूर्वं
एकप्रातिपदिकमपि एकपूर्वं विद्यते केन व्यपदेशयुद्भावेन कृत्वा तत्रापि ठञ् प्रत्ययः कर्तुं शक्यते वा इति पृच्छति अवगतं इतः पूर्वं व्यपदेशयुद्भावविषये पठितम् अतः तदाधारीकृत्य पृच्छति नन्वेवं सूत्रान्तात् तत्सूत्रं किं तदस्यास्त्यस्मिन्निति न तत् क्रतूक्तादि सूत्रान्तात् ठक् वद पुनः कल्पसूत्रमधीतेति काल्पसूत्रिकः कल्पसूत्रमधीतेति काल्पसूत्रिकः बोधायनसूत्रमधीतेति बौधायनसूत्रिकः तव सूत्रं किं स्वकीयं सूत्रं विश्वामित्रगोत्रः वा सूत्रं किम् इति वदामि सूत्रं किमिति पृच्छामि तव सूत्रं किम् अभिवादये इति वद अभिवादये किमपि नास्ति वा तव कात्यायनसूत्रम् अधीते इति कात्यायनसूत्रिकः इति भवति केवलं सूत्रे अधीते इत्यपि भवति वा इति पृच्छति तदनन्तरं दशान्त तदस्मिन्नधिकमिति दशान्तात् दः वद तदनन्तरम् एकगो पूर्वात् ठञ् नित्यम् इत्यादेः केवलसूत्रशब्द दशन् शब्द एकशब्दादिष्वपि प्रवृत्तिः व्यपदेशिवद्भावात् स्यात् अतः इत्युक्ते तन्निवृत्तये तद्व्यावृत्तये आहं व्यपदेशिवद्भावः प्रातिपदिकेन व्यपदेशिवद्भावः नास्ति इत्युक्ते प्रातिपदिकम् आदाय प्रातिपदिकम् आदाय इत्युक्ते प्रातिपदिकं निमित्तत्वेन अथवा उद्देश्यत्वेन आश्रित्य यत् कार्यं तस्मिन् कार्ये व्यपदेशवद्भावः नास्ति एतत् सर्वं कुत्र अस्ति चतुर्थाध्याये पञ्चमाध्याये च तत्र प्रातिपदिकादि अनुवर्तते एवञ्च सूत्रान्तादि इति प्रातिपदिकविशेषणं दशान्तादि इति प्रातिपदिकविशेषणं तद्वत् एकगोपूर्वादि इति प्रातिपदिकविशेषणम् अतः प्रातिपदिकेन व्यपदेशविद्भावः नास्ति अवगतम् एवञ्च तत्र केवल सूत्रशब्दात् ठक् प्रत्ययः न भवति केवल दशप्रातिपदिकात् डप् प्रत्ययः न भवति तदनन्तरं केवल एकप्रातिपदिकात् ठञ् प्रत्ययः अपि न भवति पूर्वात् सपूर्वादिनिः इति एकयोगे कर्तव्ये पृथग् योगकरणम् अस्यां ज्ञापकम् इदानीं सूत्रद्वयम् अस्माकम् अष्टाध्याय्यां विद्यते पूर्वात् इनिः सपूर्वाच्च इति विद्यते पूर्वात् पूर्व इति प्रातिपदिकात् कृतम् अनेन इत्यर्थे इनि प्रत्ययः भवति इत्युक्ते सर्वैः अपि कृतम् अनेन तावत् किं रामानुजेन पूर्वमेव कृतं तर्हि पूर्वी किं भवति पूर्वी पूर्वम् अनेन कृतं पूर्वम् अस्य अस्ति इति पूर्व प्रातिपदिकादि इनि प्रत्ययः पूर्व इनि नकारोत्तर इकारस्य लोपः पूर्व इन् मकारोत्तर इकारस्य लोपः यस्येति च पूर्व इन् पूर्विन् रामानुजः पूर्वी अस्ति इत्युक्ते पूर्वमेव चायपानं कृतवान् इत्युक्ते निद्रा मास्तु तृतीयवादने निद्रा मास्तु इति गत्वा चायपानं सर्वं समाप्य आगतवान् पूर्वी तदनन्तरं सपूर्वात् पूर्वात् अन्यत् सूत्रं पूर्वात् इति अनुवर्तते सपूर्वात् न केवलं पूर्व इति प्रातिपदिकात् सपूर्वात् इत्युक्ते पूर्वेण सह वर्तते इति सपूर्वं यस्मात् पूर्व इति प्रातिपदिकात् पूर्वत्र अन्यत् किमपि प्रातिपदिकम् अस्ति तादृशपूर्वप्रातिपदिकादपि इनि प्रत्ययः भवति कृतं कथं भुक्तपूर्व इत्युक्ते पूर्वं भुक्तम् अनेन इतः पूर्वं तावत् केवलपूर्वशब्दात् इनि प्रत्ययः इदानीं भुक्तपूर्व इति प्रातिपदिकात् इनि प्रत्ययः भुक्तपूर्व तत् कथमस्ति सपूर्वं पूर्वमस्ति सपूर्वं तदपि पूर्व इति प्रातिपदिकमेव
परन्तु केवलपूर्व इति प्रातिपदिकं नास्ति सपूर्वं तत्र पूर्वशब्देन तत्र देशः स्वीकर्तव्यः पूर्वस्मिन् देशे कोऽपि शब्दः अस्ति कः शब्दः भुक्तशब्दः अस्ति एवञ्च पूर्व इनि पूर्वी इत्यत्र तावत् केवलपूर्वप्रातिपदिकं भुक्तपूर्व इत्यत्र सपूर्वं पूर्वप्रातिपदिकम् अस्ति तस्मादपि इनि प्रत्ययः भवति तेन किं भवति भुक्तपूर्वी रामानुजः भुक्तपूर्वी रामानुजः पीतपूर्वी पीतं पूर्वम् अनेन इति पीतपूर्वी इति भवति अवगतं जातम् इदानीं विचारः किमर्थं पाणिनिः सूत्रद्वयं करोति पूर्वात् इनिः इति विद्यते किल पूर्वात् प्रातिपदिकात् इनिः इति आगच्छति तर्हि प्रातिपदिकात् इत्येतत् प्रति पूर्वात् इति विशेषणं तर्हि सूत्रस्य अयमर्थः भवति पूर्वान्तात् प्रातिपदिकात् इनि प्रत्ययः तेन किं भवति भुक्तपूर्व इति प्रातिपदिकं कथमस्ति पूर्वान्तं विद्यते तस्मात् इनि प्रत्ययः एकः विषयः एवञ्च भुक्तपूर्वी इत्यादि रूपाणि सिद्ध्यन्ति एकः विषयः केवलपूर्वप्रातिपदिकं विद्यते किल तत् कथं विद्यते पूर्वान्तं नास्ति तथापि व्यपदेशिवद्भावेन तत् पूर्वान्तत्वम् आनीय व्यपदेशिवद्भावेन केवलपूर्व इति प्रातिपदिकं पूर्वान्तं विद्यते इति स्वीकृत्य ततः इनि प्रत्यये पूर्वी इति रूपमपि सिद्ध्यति किल तर्हि किं पूर्वादिनिः इति एकमेव सूत्रमस्तु सपूर्वाच्च इति सूत्रमेव मास्तु अवगतं पूर्वादिनिः इत्युक्ते एव पूर्वान्तादिनिः इति भवति पूर्वान्तात् प्रातिपदिकात् इत्युक्ते भुक्तपूर्व इत्यादिभ्यः इनि प्रत्ययः प्रथमं भवति केवलपूर्वप्रातिपदिकात् न भवति तत्र पूर्वान्तत्वं व्यपदेशिवद्भावेन आनीय साधयितुं शक्नुमः एवञ्च सपूर्वात् पूर्वात् इनिः किम् इति पूर्वात् न वदामि पूर्वात् इनिः इति पृथक् सूत्रं सपूर्वाच्च इति पृथक् सूत्रं पृथक् सूत्रकरणं व्यर्थम् एकः विषयः तर्हि सपूर्वात् पूर्वात् इनिः इति वदामः इत्युक्ते तदपि मास्तु पूर्वात् इनिः इत्युक्ते एव पूर्वान्तात् भवति पूर्वान्तं प्रातिपदिकं कथं भवति सपूर्वं भवति अतः सपूर्वात् इति शब्दः अपि मास्तु योगः एकः एव द्वितीयः योगस्य योजनमपि न आवश्यकम् एवं कर्तुं शक्यते किल रूपमे सिद्ध्यति किल तथा सति पाणिनिः तथा न करोति पूर्वादिनिः इति पृथक् करोति सपूर्वाचि इति पृथक् पठति तेन ज्ञायते एवं एका परिभाषा प्राचीना विद्यते का परिभाषा प्रातिपदिकविषये व्यपदेशिवद्भावः नास्ति इति तर्हि सः न्यायः ममापि इष्टः अन्यत्र एवञ्च अत्रापि पूर्वादिनिः इति उक्त्वा तेनैव पूर्वान्तात् इनिः भवति इति यदि सत्यं तत्रैव अस्ति चतुर्थाध्याये अनुवर्तते सत्यं यतः एते प्रत्ययाः तद्धितप्रत्ययाः किल तद्धितप्रत्ययाः एवञ्च एवं तद्धितप्रत्ययः एवं कर्तुं शक्नुमः तथा न पठितवान् तेन किं ज्ञायते एवमेका परिभाषा अस्ति अनया परिभाषया किं भवति व्यपदेशोद्भावः निषिद्धः भवति एवञ्च पूर्वादिनिः इति यदि अहं पठिष्यामि तर्हि केवलपूर्वप्रातिपदिकादेव इन् प्रत्ययः भवति पूर्वान्तात् न भवति इति कृत्वा सः पुनः आरभते एवञ्च पृथक् सूत्रद्वयकरणं सपूर्वादिनिः इति तथा पठनं तेन ज्ञायते व्यपदेशिवद्भावः अप्रातिपदिकेन इति एका परिभाषा अस्ति इति तद्भवति तदनन्तरं किं भवति कृतपूर्व कथमस्ति पूर्वान्तं विद्यते तस्मात् सिद्ध्यति केवलपूर्वप्रातिपदिकात् कथं भवति इदानीम् अस्माकं रूपद्वयम् इष्टं कृतपूर्वी इत्यादि रूपम् इष्टं पूर्वी इत्यादि रूपम् इष्टम् इदानीं पूर्वादिनिः इति एकमेव सूत्रं विद्यते इति चिन्तय
तर्हि किं भवति येन वयस्तन्तस्य तेन पूर्वान्तात् प्रातिपदिकात् इनिः इत्यर्थः भवति तेन किं भवति भुक्तपूर्व इति तावत् पूर्वान्तं प्रातिपदिकं विद्यते तत् सिद्ध्यति केवलपूर्वी इति न सिद्ध्यति तदर्थं किं कर्तव्यं व्यपदेशविद्भावः आश्रयणीयः एवञ्च व्यपदेशविद्भाव आश्रयणेन प्रथमं येन वयस्तन्तस्य इति सञ्चारेण कृतपूर्वी इत्यादिकं सिद्ध्यति तदनन्तरं व्यपदेशविद्भावेन पूर्वी इत्यादिकं सिद्ध्यति एवम् उपायः अस्ति सति उपाये तम् उपायम् अनादृत्य पृथक् एकं सूत्रं करोति इत्युक्ते किमपि कारणम् अस्ति किं तत् कारणम् अयं चिन्तयति पाणिनिः यदि त्वदुक्तप्रकारम् अहम् अङ्गीकरोमि तर्हि त्वदुक्तप्रकारस्य कदाचित् बाधः भवति कया अनया परिभाषया इयं परिभाषा किं वदति प्रातिपदिकविषये व्यपदेशविद्भावः नास्ति इति वदति तर्हि पूर्वान्तात् प्रातिपदिकात् इनिः इत्यनेन कृतपूर्वी इत्यादि रूपाणि सिद्ध्यन्ति परन्तु केवलपूर्वप्रातिपदिकविषये व्यपदेशविद्भावः नाश्रयणीयः इति निषेधात् तत् न सिद्ध्यति अतः इमां परिभाषां मनसि निधाय एव एतस्याः अनया परिभाषया बाधः मा भूतु कस्य व्यपदेशविद्भावस्य वस्तुतः बाधः भवति तेन बाधेन रूपं न सिद्ध्यति इति कृत्वा अमुम् उपायं त्यक्तवान् कम् उपायं व्यपदेशविद्भाव आश्रयण रूपम् उपायं त्यक्तवान् किं करोति इत्युक्ते इयं अनया परिभाषया व्यपदेशविद्भावस्य बाधः भवति इति कृत्वा कस्य विषये प्रातिपदिकविषये सूत्रद्वयकरणं किञ्च तत्रापि वस्तुतः यदा पृथक् विषयकत्वं तदानीमेव किल सूत्रद्वयकरणम् एवञ्च एतद् विषयद्वयं पृथक् पृथक् विद्यते इति तस्य मनसि विद्यते पृथक् पृथक् तद्रूपं विषयद्वयमपि सिद्ध्येति इति कृत्वा पृथक् कृतवान् पूर्वात् सपूर्वादिनिः इति एकयोगे एव कर्तव्ये पृथक् योगकरणम् अस्यां ज्ञापकं न च इष्टादिभ्यः इति सूत्रे अनुवृत्त्यर्थं तथा पाठः अदेव अनिष्टि इत्यादि सिद्धि इति वाच्यं ज्ञापकरभाष्य प्रामाण्येन अनिष्टि इत्यादि प्रयोगाणाम् अनिष्टत्वात् तदनन्तरम् इदानीं यदा तावत् एकः शब्दः अथवा एकः प्रयोगः असाधुः भवति तदानीमेव वयं किं कुर्मः किमर्थम् असाधुः नास्ति व्यर्थम् अस्ति तदानीमेव किमर्थं व्यर्थम् एवं कुरुते पाणिनिः इति विचारं कुर्मः व्यर्थं सत् तत् ज्ञापकं भवति व्यर्थं न अन्यस्य कस्यापि ज्ञापकं भवति तत् इति इदानीं कश्चन किं वदति इदं व्यर्थं नास्ति किं व्यर्थं नास्ति सपूर्वाच्च इति पदं किल तत्तावत् इष्टादिभ्यः इत्यत्र अनुवृत्त्यर्थं कः अर्थः इष्टादिभ्यश्च इति एकं सूत्रं विद्यते इष्टादिगणपठितेभ्यः प्रातिपदिकेभ्यः इनि प्रत्ययः भवति इष्टम् अनेन इति इष्टी इष्टमस्य अस्ति इति इष्टी इति विद्यते न केवलम् इष्टादिभ्यः इष्टान्तादिभ्यः अपि प्रातिपदिकेभ्यः इष्टान्तादिभ्यः इत्युक्ते अनिष्टम् अस्य अस्ति इति अनिष्टम् अनिष्टी तदपि सिद्ध्येत् रूपद्वय कश्चन पृच्छति अन्ते तावत् एवं नास्ति इति वदति इष्टी इत्यपि रूपं सिद्ध्येत अनिष्टी इत्यपि रूपं सिद्ध्येते इष्टी इत्यत्रापि इनि प्रत्ययः इष्टः अनिष्टी इत्यत्रापि इनि प्रत्ययः इष्टः इष्टी इत्यत्र इष्ट इति प्रातिपदिकम् अनिष्टी इत्यत्र अनिष्ट इति इष्टान्तं विद्यते इष्टप्रातिपदिकं नास्ति परन्तु इष्टान्तं विद्यते एवमस्ति तत्र वस्तुस्थितिः सूत्रं किं वदति इत्युक्ते इष्टादिभ्यः प्रातिपदिकेभ्यः इनि प्रत्ययः तथा एव भवति यदि एवमेव स्यात् तर्हि इष्टि इत्यादि सिद्ध्यति अनिष्टि इत्यादि न सिद्ध्यति तत्तावत् साधनीयं कश्चन वदति एवम् अतः त्वया किमुक्तं पूर्वादिनिः सपूर्वाच्च इत्यत्र सूत्रद्वयकरणं व्यर्थमिति किल उक्तं किल व्यर्थं नास्ति सपूर्वात् इति शब्दः इष्टादिभ्यश्च इति सूत्रे अनुवर्तेत तदानीमेव किं भवति सपूर्वादिभ्यः इष्टादिभ्यः इनिः इत्यर्थः सिद्ध्यति एवञ्च न केवलं शुद्धेभ्यः इष्टादिभ्यः इनि प्रत्ययः
पूर्वं किञ्चित् स्यात् सपूर्वेभ्यः अपि इष्टादिभ्यः इनि प्रत्ययः भवति इत्यर्थः सिद्ध्यति तेन किं भवति अनिष्ट इति कथं विद्यते सपूर्व इष्टप्रातिपदिकं विद्यते इति कृत्वा ततः भवति अतः तत्र अनुवृत्त्यर्थमेव किं कृतवान् पूर्वादिनिः इति एकं सूत्रं कृतवान् सपूर्वाच्च इति पृथक् योगं कृतवान् अतः पृथक् योगकरणस्य वैयर्थ्यं नास्ति साफल्यमस्ति यदि वैयर्थ्यं नास्ति इति अस्याः परिभाषायाः ज्ञापकम् इति कथं वक्तुं शक्यते इति पृच्छति इष्टादिभ्यः इति सूत्रे अनुवृत्त्यर्थं तथा पाठः अत एव अनिष्टि इत्यादि सिद्धिः इति न च वाच्यं सत्यं तव युक्तिः तावत् साध्वी एव अस्ति परन्तु पश्य भाष्यकाराः अस्मदपेक्षया अत्यन्तं प्रामाणिकाः ते किम् अवदन् इत्युक्ते तत्र सपूर्वाच्च इति पृथक् योगकरणमेव अस्याः परिभाषायाः ज्ञापकम् इति ते एव उक्तवन्तः अहं न उक्तवान् सपूर्वाच्च इति पृथक् योगकरणमेव अस्याः ज्ञापकं यदि तदेव अस्याः ज्ञापकमिति अङ्गीकर्तव्यं तर्हि सपूर्वाच्च इति शब्दः व्यर्थः इति वक्तव्यं यदि व्यर्थः इति वक्तव्यं तर्हि तस्य उत्तरत्र अनुवृत्त्यर्थं तस्य पाठः इति नाङ्गीकर्तव्यम् अतः व्यर्थः इत्येव अङ्गीक्रियतां भाष्यकारवचनात् इति वदति तदानीम् अयं पृच्छति तर्हि इष्टि इत्येव सिद्ध्यति अनिष्टि इति न सिद्ध्यति किल इति पृच्छति तत्र अयं वदति यतः भाष्यकारः एवम् अभिप्रैति तेन ज्ञायते अनिष्टि इत्यादयः प्रयोगाः असाधवः अनिष्टि इत्यादयः प्रयोगाः एव न सन्ति ये न सन्ति तेषां साधनाय किमर्थं यतते अतः इष्टादिभ्यः इत्यत्र अनुवृत्त्यर्थं सपूर्वाच्च इति पाठः इति कथनम् अयुक्तम् अवगतं वा ज्ञापकपरभाष्यप्रामाण्येन यत् भाष्यं ज्ञापकम् अस्ति तादृशभाष्यं प्रमाणीकृत्य अनिष्टि इत्यादि प्रयोगानाम् अनिष्टत्वात् अन्यत्र वदति एवमेव मम अभिप्रायः समाप्तं किञ्च अन्यत् त्वां पृच्छामि पश्य यदि एकं सूत्रं विद्यते किं सपूर्वात् पूर्वात् इनिः इति एवं पाठे कृतेपि सपूर्वात् इति शब्दः अनुवर्तयितुं शक्यते किल यदि तव अत्यन्तम् इष्टं वस्तुतः आचार्यस्य पाणिनेः अयम् अभिप्रायः कः इत्युक्ते इष्टादिभ्यः इति सूत्रे सपूर्वात् इति शब्दस्य अनुवृत्तिः स्यात् तर्हि पृथगेव सः पठेत् इति न नियमः सपूर्वात् पूर्वाच्च इति पाठे कृतेपि एकदेशे स्वरितप्रतिज्ञया सपूर्वात् इति शब्दम् अनुवर्तयितुं शक्नुमः परन्तु तथा न कृतवान् सः तेन ज्ञायते अनुवृत्त्यर्थम् इति न वक्तव्यम् एकयोगेपि तावतः उत्तरत्र अनुवृत्तौ बाधकाभावाच्च एवञ्च किं ज्ञातमिदानीम् अत एव नान्तात् असंख्यादेः इत्यर्थम् अन्यथा पञ्चमः इत्यादावपि व्यपदेशविद्भावेन संख्यादित्वात् तद्वैयर्थ्यं स्पष्टमेव अनन्तरं पश्यामः श्रीगुरुभ्यो नमः।